श्रीमदीश्वरकृष्णविरचिता सांख्यकारिका। दुःखत्रयाभिघातात् जिज्ञासा तदपघातके हेतौ दृष्टे सा पार्था चेन्नैकान्तात्यन्ततो भावात्। दृष्टवदानुश्रविकः स ह्यविशुद्धिक्षयातिशययुक्तः तद्विपरीतः श्रेयान् व्यक्ताव्यक्तज्ञविज्ञानात्। मूलप्रकृतिरविकृतिर्महदाद्याः प्रकृतिविकृतयः सप्त षोडशकस्तु विकारो न प्रकृतिर्न विकृतिः पुरुषः। दृष्टमनुमानमाप्तवचनञ्च सर्वप्रमाणसिद्धत्वात् त्रिविधं प्रमाणमिष्टं प्रमेयसिद्धिः प्रमाणाद्धि। प्रतिविषयाध्यवसायो दृष्टं त्रिविधमनुमानमाख्यातं तल्लिङ्गलिङ्गिपूर्वकमाप्तश्रुतिराप्तवचनन्तु। सामान्यतस्तु दृष्टादतीन्द्रियाणां प्रतीतिरनुमानात् तस्मादपि चासिद्धं परोक्षमाप्तागमात् सिद्धम्। अतिदूरात् सामीप्यात् इन्द्रियघातान्मनोनवस्थानात् सौक्ष्म्याद्व्यवधानादभिभवात् समानाभिहाराच्च। सौक्ष्म्यात्तदनुपलब्धिर्नाभावात् कार्यतस्तदुपलब्धेः महदादितच्च कार्यं प्रकृतिस्वरूपं विरूपञ्च। असदकरणादुपादानग्रहणात् सर्वसम्भवाभावात् शक्तस्य शक्यकरणात् कारणभावाच्च सत्कार्यम्। हेतुमदनित्यमव्यापि सक्रियमनेकमाश्रितं लिङ्गं सावयवं परतन्त्रं व्यक्तं विपरीतमव्यक्तम्। त्रिगुणमविवेकिविषयः सामान्यमचेतनं प्रसवधर्मि व्यक्तं तथा प्रधानं तद्विपरीतस्तथा च पुमान्। प्रीत्यप्रीतिविषादात्मकाः प्रकाशप्रवृत्तिनियमार्थाः अन्योन्याभिभवाश्रयजननमिथुनवृत्तयश्च गुणाः। सत्त्वं लघुप्रकाशकमिष्टमुपष्टम्भकं चलञ्च रजः गुरुवर्णकमेव तमः प्रदीपवच्चार्थतो वृत्तिः। अविवेक्यादेः सिद्धिस्त्रैगुण्यात् तद्विपर्ययाभावात् कारणगुणात्मकत्वात् कार्यस्याव्यक्तमपि सिद्धम्। भेदानां परिमाणात् समन्वयाच्छक्तितः प्रवृत्तेश्च कारणकार्यविभागादविभागाद्वैश्वरूप्यस्य कारणमस्त्यव्यक्तं प्रवर्तते त्रिगुणतः समुदयाच्च परिणामतः सलिलवत् प्रतिगुणाश्रयविशेषात्। सङ्घातपरार्थत्वात् त्रिगुणादिविपर्ययादधिष्ठानात् पुरुषोऽस्ति भोक्तृभावात् कैवल्यार्थं प्रवृत्तेश्च। जननमरणकरणानां प्रतिनियमादयुगपत्प्रवृत्तेश्च पुरुषबहुत्वं सिद्धं त्रैगुण्यविपर्ययाच्चैव। तस्माच्च विपर्यासात् सिद्धं साक्षित्वमस्य पुरुषस्य कैवल्यं माध्यस्थ्यं द्रष्टृत्वमकर्तृभावश्च। तस्मात् तत्संयोगादचेतनं चेतनावदिवलिङ्गं गुणकर्तृत्वेऽपि तथा कर्तेव भवत्युदासीनः। पुरुषस्य दर्शनार्थं कैवल्यार्थं तथा प्रधानस्य पङ्वन्धवदुभयोरपि संयोगस्तत्कृतः सर्गः। प्रकृतेर्महांस्ततोऽहङ्कारस्तस्माद्गणश्च षोडशकः। तस्मादपि षोडशकात् पञ्चभ्यः पञ्चभूतानि। अध्यवसायो बुद्धिर्धर्मो ज्ञानं विराग ऐश्वर्यं सात्विकमेतद्रूपं तामसमस्माद्विपर्यस्तम्। अभिमानोऽहङ्कारः तस्माद्विविधः प्रवर्तते सर्गः। एकादशकश्च गणस्तन्मात्रपञ्चकश्चैव। सात्विक एकादशकः प्रवर्तते वैकृतादहङ्कारात् भूतादेस्तन्मात्रः स तामसस्तैजसादुभयम्। बुद्धीन्द्रियाणि चक्षुः श्रोत्रघ्राणरसनत्वगाख्यानि वाक्पाणिपादपायूपस्थानि कर्मेन्द्रियाण्याहुः। उभयात्मकमत्र मनः
संकल्पकमिन्द्रियञ्च साधर्म्यात् गुणपरिणामविशेषान्नानात्वं बाह्यभेदाश्च रूपादिषु पञ्चानामालोचनमात्रमिष्यते वृत्तिः वचनादानविहरणोत्सर्गानन्दाश्च पञ्चानाम् स्वालक्षण्यं वृत्तिस्त्रयस्य सैषा भवत्यसामान्या सामान्यकरणवृत्तिः प्राणाद्या वायवः पञ्च युगपच्चतुष्टयस्य तु वृत्तिः क्रमशश्च तस्य निर्दिष्टा दृष्टे तथाप्यदृष्टे त्रयस्य तत्पूर्विका वृत्तिः स्वां स्वां प्रतिपद्यन्ते परस्पराकूतहेतुकां वृत्तिं पुरुषार्थ एव हेतुर्न केनचित् कार्यते करणं त्रयोदशविधं तदाहरणधारणप्रकाशकरं कार्यञ्च तस्य दशधा हार्यं धार्यं प्रकाश्यञ्च अन्तःकरणं त्रिविधं दशधा बाह्यं त्रयस्य विषयाख्यं साम्प्रतकालं बाह्यं त्रिकालमाभ्यन्तरं करणम् बुद्धीन्द्रियाणि तेषां पञ्चविशेषा विशेषविषयाणि वाग्भवति शब्दविषया शेषाणि तु पञ्चविषयाणि सान्तःकरणा बुद्धिः सर्वं विषयमवगाहते यस्मात् तस्मात् त्रिविधं करणं द्वारिद्वाराणि शेषाणि एते प्रदीपकल्पाः परस्परविलक्षणा गुणविशेषाः कृत्स्नं पुरुषस्यार्थं प्रकाश्य बुद्धौ प्रयच्छन्ति सर्वं प्रत्युपभोगं यस्मात् पुरुषस्य साधयति बुद्धिः सैव च विशिनष्टि पुनः प्रधानपुरुषान्तरं सूक्ष्मम् तन्मात्राण्यविशेषास्तेभ्यो भूतानि पञ्चभ्यः एते स्मृता विशेषाः शान्ता घोराश्च मूढाश्च सूक्ष्मा माता पितृजाः सह प्रभूतैस्त्रिधा विशेषाः स्युः सूक्ष्मास्तेषां नियता माता पितृजाः निवर्तन्ते पूर्वोत्पन्नमसक्तं नियतं महदादिसूक्ष्मपर्यन्तं संसरति निरुपभोगं भावैरधिवासितं लिङ्गम् चित्रं यथाश्रयमृते स्थाण्वादिभ्यो विना यथा छाया तद्वद्विना विशेषैर्न तिष्ठति निराश्रयं लिङ्गम् पुरुषार्थहेतुकमिदं निमित्तनैमित्तिकप्रसङ्गेन प्रकृतेर्विभुत्वयोगान्नटवद् व्यवतिष्ठते लिङ्गम् सांसिद्धिकाश्च भावाः प्राकृतिकाः वैकृतिकाश्च धर्माद्याः दृष्टाः करणाश्रयिणः कार्याश्रयिणश्च कललाद्याः धर्मेण गमनमूर्ध्वं गमनमधस्ताद्भवत्यधर्मेण ज्ञानेन चापवर्गो विपर्ययादिश्यते बन्धः वैराग्यात् प्रकृतिलयः संसारो भवति राजसाद्रागात् ऐश्वर्यादविघातो विपर्ययात् तद्विपर्यासः एष प्रत्ययसर्गो विपर्ययाशक्तितुष्टिसिद्ध्याख्यः गुणवैषम्यविमर्दात् तस्य च भेदास्तु 50 पञ्चविपर्ययभेदाः भवन्त्यशक्तिस्तु करणवैकल्यात् 28 भेदा तुष्टिर्नवधाष्टधा सिद्धिः भेदस्तमसोऽष्टविधो मोहस्य च 10 विधो महामोहः तामिस्रोष्टादशधा तथा भवत्यन्धतामिस्रः एकादशेन्द्रियवधाः सह बुद्धिवधैरशक्तिरुद्दिष्टा 17 बुद्धेर्विपर्ययात् तुष्टिसिद्धीनाम् आध्यात्मिक्यश्च तस्रः प्रकृत्युपादानकालभाग्याख्याः बाह्या विषयो परमात् 5 ऊहः शब्दोऽध्ययनं दुःखविघातास्त्रयः सुहृत्प्राप्तिः दानञ्च सिद्धयोष्टौ सिद्धेः पूर्वोऽङ्कुशस्त्रिविधः न विना भावैर्लिङ्गं न विना लिङ्गेन भावनिर्वृत्तिः लिङ्गाख्यो भावाख्यस्तस्माद्विविधः प्रवर्तते सर्गः
अष्टविकल्पो दैवस्तैर्यग्योनश्च पञ्चधा भवति मानुषकश्चैकविधः समासतो भौतिकः सर्गः ऊर्ध्वं सत्त्वविशालस्तमो विशालश्च मूलतः सर्गः मध्ये रजो विशालो ब्रह्मादिस्तम्बपर्यन्तः तत्र जरामरणकृतं दुःखं प्राप्नोति चेतनः पुरुषः लिङ्गस्याविनिवृत्तेस्तस्माद् दुःखं स्वभावेन इत्येषः प्रकृतिकृतो महदादिविशेषभूतपर्यन्तः प्रतिपुरुषविमोक्षार्थं स्वार्थ इव परार्थ आरम्भः वत्सविवृद्धिनिमित्तं क्षीरस्य यथा प्रवृत्तिरज्ञस्य पुरुषविमोक्षनिमित्तं तथा प्रवृत्तिः प्रधानस्य औत्सुक्यनिवृत्त्यर्थं यथा क्रियासु प्रवर्तते लोकः पुरुषस्य विमोक्षार्थं प्रवर्तते तद्वदव्यक्तम् रङ्गस्य दर्शयित्वा निवर्तते नर्तकी यथा नृत्यात् पुरुषस्य तथात्मानं प्रकाश्य विनिवर्तते प्रकृतिः नानाविधैरुपायैरुपकारिण्यनुपकारिणः पुंसः गुणवत्यगुणस्य सतस्तस्यार्थमपार्थकञ्चरति प्रकृतेः सुकुमारतरं न किञ्चिदस्तीति मे मतिर्भवति या दृष्टास्मीति पुनर्न दर्शनमुपैति पुरुषस्य तस्मान्न बध्यतेद्धा न मुच्यते नापि संसरति कश्चित् संसरति बध्यते मुच्यते च नानाश्रया प्रकृतिः रूपैः सप्तभिरेव तु बध्नात्यात्मानमात्मना प्रकृतिः सैव च पुरुषार्थं प्रति विमोचयत्येकरूपेण एवं तत्त्वाभ्यासान्नास्मि न मे नाहमित्यपरिशेषम् अविपर्ययाद्विशुद्धं केवलमुत्पद्यते ज्ञानम् तेन निवृत्तप्रसवामर्थवशात् सप्तरूपविनिवृत्तां प्रकृतिं पश्यति पुरुषः प्रेक्षकवदवस्थितः स्वस्थः रङ्गस्य इत्युपेक्षक एको दृष्टाहमित्युपरमत्येका सति संयोगेऽपि तयोः प्रयोजनं नास्ति सर्गस्य सम्यग्ज्ञानाधिगमाद् धर्मादीनामकारणप्राप्तौ तिष्ठति संस्कारवशात् चक्रभ्रमिवधृतशरीरः प्राप्ते शरीरभेदे चरितार्थत्वात् प्रधानविनिवृत्तौ ऐकान्तिकमात्यन्तिकमुभयं कैवल्यमाप्नोति पुरुषार्थज्ञानमिदं गुह्यं परमर्षिणा समाख्यातं स्थित्युत्पत्तिप्रलयाश्चिन्त्यन्ते यत्र भूतानाम् एतत्पवित्रमग्र्यं मुनिरासुरयेऽनुकम्पया प्रददौ आसुरिरपि पञ्चशिखाय तेन च बहुधा कृतं तन्त्रम्।